तडिल्लेखा तन्वी तपन शशि वैश्वानरमयी निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माडव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः तदति परमानन्दलहरी भवानी त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तथैव त्वं तस्मै दिशसि निजसायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्याम् आनम्रं कुटिलशशिचूडालमकुटम् जगत्सूते दाता हरिरवधिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीश स्थिरयति सदा पूर्वः सर्वं तदिदम् अनुगृह्णाति च शिवः तवाज्ञाम् आलम्ब्य क्षणचलितयोः ब्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्यार्विरचिता तथा हि त्वत्पादोद्वहन मणिपीडस्य निकटे स्थिता हे देशश्वत् मुकुलितकरोतं समकुटा विरिञ्चित् पञ्चत्वं व्रजते हरिराप्नोति विरतिं विनाशं केनाशो भजते तनतो याति निधनं वितन्त्री माहेन्द्री विदतिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सदि त्वत्पतिरसौ जपो जल्पशिल्पं सकलमभिमुद्रा विरचना गतिप्रादक्षिण्यक्रमणम् अशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलम् आत्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मेर्विलसितम् सुधामपि आस्वाद्य प्रतिपय जरा मृत्युहरिणीं विपन्त्यन्ते विश्वे विधिसतमखाद्यातिविशतः करालं यक्ष्वेलं कबलितवदकालकलना न शम्भोः तन्मूलं तव जननि ताडङ्गमहिमा किरीटं वैरिञ्चं परिहरपुरकैठवबिडः कटोरे कोटीरे स्खलसे जहिजं भारिमकुटं प्रणम्रे श्वेतेषु प्रसभमुपयाडस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिः विजयते स्वदेहो भूताभिः गृणिभिः अनिमाद्याभिः अभितः निषेवे नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिणयनसमर्थिं त्रिणयतो महासंवर्धाग्निः विरजयति नीराञ्जनविधिम्